वैशालीनन्दः अस्ति। अहम् अष्टमकक्षायां पठामि। अद्य शिक्षकदिवसस्य अवसरे अहं भाषणं वदामि। शिक्षणम् एव मानवतां बोधयति। शिक्षणेन विना मानवजीवनं पशुवदेव। प्राचीनकाले अस्माकं देशे गुरुप्रणाल्या शिक्षणं प्रचलति स्म। गुरूणाम् आश्रमः, गुरुकुलानि आसन्, येषु गुरवः छात्रेभ्यः शिक्षणं यच्छन्ति स्म। किन्तु वर्तमानकाले प्रतिनगरं प्रतिग्रामं शिक्षणप्रदानार्थं शैक्षणिकसंस्थाः सन्ति। तथापि सर्वेभ्यः शिक्षणं न प्राप्यते। शिक्षकाः चरित्रवन्तः, लोभरहिताः, परोपकारिणः च भवति। प्राचीनकाले सर्वेपि गुरवः उपयुक्तचरित्रवन्तः आसन्, किन्तु वर्तमानकाले धनप्रधानः अस्ति। इत्यतः शिक्षकेभ्यः अपि वेतनस्य अति आवश्यकता वर्तते। शिक्षकः प्रत्येकजनं मौलिकजीवनम् अध्यापयति। अतः शिक्षकाणां सन्माननाय शिक्षकदिवसस्य आचरणस्य परम्परा प्रारब्धा।